Patna Manwanta Mehmano. Para pujian Maulana Mahfud, Adarnya Dr. Gunawan Shah, Padani Chukyase, Ane Apne Me Pino Aukara Diyeche, Sathe Pustaka Lekhika Manisha Manish Pa Upasthit Chhe, तस्मात् यज्ञात् सर्वभूताः साम्रतां प्रखदाज्यम् असंस्तांश्चगरे वायव्यानारण्याग्राम्याश्च जे तस्मात् यज्ञात् सर्वभूत रेचः सामानि जगनीरे छन्दाकुंसि जग्नीरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्तजे केचो भयादतः गावोह जग्नीरे तस्मात्तस्माज्जाता अजावयः तञ्जग्नाम्बरे प्रोक्षं पुरुखं